श्री बृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यं ऊरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री ब्रह्मयामले श्री बृहस्पति कवचम् श्री गुरोर्पणमस्तु। ओम ब्रीं बृहस्पतये नमः। श्री बृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यं ऊरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री ब्रह्मयामले श्री बृहस्पति कवचम् श्री गुरोर्पणमस्तु। ओम ब्रीं बृहस्पतये नमः। श्री बृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यं ऊरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री ब्रह्मयामले श्री बृहस्पति कवचम् श्री गुरोर्पणमस्तु। ओम ब्रीं बृहस्पतये नमः। श्री बृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः।
कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्यं ऊरु मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री ब्रह्मयामले श्री बृहस्पति कवचं श्री गुरोर्पणमस्तु। ओम ब्रीं बृहस्पतये नमः। श्री बृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्यं ऊरु मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री ब्रह्मयामले श्री बृहस्पति कवचं श्री गुरोर्पणमस्तु। ओम ब्रीं बृहस्पतये नमः। श्री बृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्यं ऊरु मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री ब्रह्मयामले श्री बृहस्पति कवचं श्री गुरोर्पणमस्तु। ओम ब्रीं बृहस्पतये नमः। श्री बृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु
करौ पातु शुभप्रदः, स्तनौ मे पातु वागीशः, कुक्षिं मे शुभलक्षणा, नाभिं देवगुरुः पातु, मध्यं पातु सुखप्रदः, कटिं पातु जगद्वन्द्यं, ऊरु मे पातु वाक्पतिः, जानुजङ्घे सुराचार्यो, पादौ विश्वात्मकस्तथा, अन्यानि यानि चाङ्गानि, रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति, सर्वत्र विजयी भवेत्। श्रीब्रह्मयामले श्रीबृहस्पति कवचं श्रीगुरोर्पणमस्तु। ॐ ब्रीं बृहस्पतये नमः। श्रीबृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम्, अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु, ललाटं पातु मे गुरुः, कर्णौ सुरगुरुः पातु, नेत्रे मे भीष्टदायकः, जिह्वां पातु सुराचार्यो, नासां मे वेदपारगः, मुखं मे पातु सर्वज्ञो, कंठं मे देवता गुरुः, भुजावाङ्गिरसः पातु, करौ पातु शुभप्रदः, स्तनौ मे पातु वागीशः, कुक्षिं मे शुभलक्षणा, नाभिं देवगुरुः पातु, मध्यं पातु सुखप्रदः, कटिं पातु जगद्वन्द्यं, ऊरु मे पातु वाक्पतिः, जानुजङ्घे सुराचार्यो, पादौ विश्वात्मकस्तथा, अन्यानि यानि चाङ्गानि, रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति, सर्वत्र विजयी भवेत्। श्रीब्रह्मयामले श्रीबृहस्पति कवचं श्रीगुरोर्पणमस्तु। ॐ ब्रीं बृहस्पतये नमः। श्रीबृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम्, अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु, ललाटं पातु मे गुरुः, कर्णौ सुरगुरुः पातु, नेत्रे मे भीष्टदायकः, जिह्वां पातु सुराचार्यो, नासां मे वेदपारगः, मुखं मे पातु सर्वज्ञो, कंठं मे देवता गुरुः, भुजावाङ्गिरसः पातु, करौ पातु शुभप्रदः, स्तनौ मे पातु वागीशः, कुक्षिं मे शुभलक्षणा, नाभिं देवगुरुः पातु, मध्यं पातु सुखप्रदः, कटिं पातु जगद्वन्द्यं, ऊरु मे पातु वाक्पतिः, जानुजङ्घे सुराचार्यो, पादौ विश्वात्मकस्तथा, अन्यानि यानि चाङ्गानि, रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति, सर्वत्र विजयी भवेत्। श्रीब्रह्मयामले श्रीबृहस्पति कवचं श्रीगुरोर्पणमस्तु। ॐ ब्रीं बृहस्पतये नमः। श्रीबृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम्, अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु, ललाटं पातु मे गुरुः, कर्णौ सुरगुरुः पातु, नेत्रे मे भीष्टदायकः, जिह्वां पातु सुराचार्यो, नासां मे वेदपारगः, मुखं मे पातु सर्वज्ञो, कंठं मे देवता गुरुः, भुजावाङ्गिरसः पातु, करौ पातु शुभप्रदः, स्तनौ मे पातु वागीशः, कुक्षिं मे शुभलक्षणा, नाभिं देवगुरुः पातु, मध्यं पातु सुखप्रदः, कटिं पातु जगद्वन्द्यं, ऊरु मे पातु वाक्पतिः,
जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री ब्रह्मयामले श्री बृहस्पति कवचं श्री गुरोर्पणमस्तु। ओम ब्रीं बृहस्पतये नमः। श्री बृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्यं ऊरु मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री ब्रह्मयामले श्री बृहस्पति कवचं श्री गुरोर्पणमस्तु। ओम ब्रीं बृहस्पतये नमः। श्री बृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्यं ऊरु मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री ब्रह्मयामले श्री बृहस्पति कवचं श्री गुरोर्पणमस्तु। ओम ब्रीं बृहस्पतये नमः। श्री बृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्यं ऊरु मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति
सर्वत्र विजयी भवेत्। श्री ब्रह्मयामले श्री बृहस्पति कवचम श्री गुरोर्पणमस्तु। ओम ब्रीं बृहस्पतये नमः। श्री बृहस्पति कवचम अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यं ऊरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री ब्रह्मयामले श्री बृहस्पति कवचम श्री गुरोर्पणमस्तु। ओम ब्रीं बृहस्पतये नमः। श्री बृहस्पति कवचम अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यं ऊरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री ब्रह्मयामले श्री बृहस्पति कवचम श्री गुरोर्पणमस्तु। ओम ब्रीं बृहस्पतये नमः। श्री बृहस्पति कवचम अभीष्टफलदं देवं सर्वज्ञं सुरपूजितं अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यं ऊरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री ब्रह्मयामले श्री बृहस्पति कवचम श्री गुरोर्पणमस्तु। ओम ब्रीं बृहस्पतये नमः। श्री बृहस्पति कवचम अभीष्टफलदं देवं
सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यं ऊरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्रीब्रह्मयामले श्रीबृहस्पति कवचं श्रीगुरोर्पणमस्तु। ॐ ब्रीं बृहस्पतये नमः। श्रीबृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यं ऊरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्रीब्रह्मयामले श्रीबृहस्पति कवचं श्रीगुरोर्पणमस्तु। ॐ ब्रीं बृहस्पतये नमः। श्रीबृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः। जिह्वां पातु सुराचार्यो नासां मे वेदपारगः। मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः। भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः। स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा। नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः। कटिं पातु जगद्वन्द्यं ऊरु मे पातु वाक्पतिः। जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा। अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः। इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्रीब्रह्मयामले श्रीबृहस्पति कवचं श्रीगुरोर्पणमस्तु। ॐ ब्रीं बृहस्पतये नमः। श्रीबृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः।
जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्यम् ऊरु मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री ब्रह्मयामले श्री बृहस्पति कवचं श्री गुरोर्पणमस्तु। ओम ब्रीं बृहस्पतये नमः। श्री बृहस्पति कवचम् अभीष्टफलदं देवं सर्वज्ञं सुरपूजितम् अक्षमालाधरं शान्तं प्रणमामि बृहस्पतिं। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः जिह्वां पातु सुराचार्यो नासां मे वेदपारगः मुखं मे पातु सर्वज्ञो कंठं मे देवता गुरुः भुजावाङ्गिरसः पातु करौ पातु शुभप्रदः स्तनौ मे पातु वागीशः कुक्षिं मे शुभलक्षणा नाभिं देवगुरुः पातु मध्यं पातु सुखप्रदः कटिं पातु जगद्वन्द्यम् ऊरु मे पातु वाक्पतिः जानुजङ्घे सुराचार्यो पादौ विश्वात्मकस्तथा अन्यानि यानि चाङ्गानि रक्षेन्मे सर्वतो गुरुः इत्येतत् कवचं दिव्यं त्रिसन्ध्यं यः पठेन्नरः सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। श्री ब्रह्मयामले श्री बृहस्पति कवचं श्री गुरोर्पणमस्तु। ओम ब्रीं बृहस्पतये नमः।